श्री गणेशाय नमः। अथ श्री ऋणमोचक मङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्। यः स्तौति च धरासुताम्। महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः, त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां, महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः, त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः। यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः। यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः। यः स्तौति च धरासुताम्। महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः, त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां, महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः, त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः। यः स्तौति च धरासुताम्। महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य, धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवान् भक्तवत्सलः, त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि, धनं देहि, त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां, महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य, धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवान् भक्तवत्सलः, त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि, धनं देहि, त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः। यः स्तौति च धरासुताम्। महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य, धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः, त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि, धनं देहि, त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां, महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य, धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः, त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि, धनं देहि, त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्। यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतितो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्। यः स्तौति च धरासुताम्। महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्माविरोधकः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूतितो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्, ऋणं न जायते तस्य, धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतां विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभागा भगवान् भक्तवत्सलः, त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः, भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः, तुष्टो ददासि साम्राज्यं हृष्टो हर्षितत्क्षणात्। विरञ्चि शक्रविष्णूनां मानुषाणां तु का कथा, तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि, धनं देहि, त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतां, महतीं श्रियमाप्नोति ह्यः परो धनदो युवा।